श्री परमात्मने नमः। ओम नमस्ते गणपतये। तमेव प्रत्यक्षं तत्त्वमसि, तमेव केवलं कर्ता असि, तमेव केवलं धर्ता असि, तमेव केवलं हर्ता असि, तमेव सर्वं खल्विदं ब्रह्मासि, तं साक्षात् आत्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुच मानवशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवज ऊर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। तं वाग्मयं तं चिन्मयः तं आनन्दमय तं ब्रह्ममय तं सच्चिदानन्दो अद्वितीयोऽसि, तं प्रत्यक्षं ब्रह्मासि, तं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं तत्तो तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। तं भूमिर् आपो अनलो अनिलो नभः तं चत्वारि वाक्पदानि। तं गुणत्रयातीतः तं अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यायन्ति नित्यं। तं ब्रह्मा तं विष्णुः तं रुद्रः तं इन्द्रः तं अग्निः तं वायुः तं सूर्यः तं चन्द्रमाः तं ब्रह्म भूर्भुवस्सरोम। गणादिपूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतरः अर्धेन्दुसलितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकार पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार च अन्त्यरूपम् बिन्दु उत्तर रूपम् नादः संधानम् संग्रहिता संधिः शेषा गणेश विद्या गणकऋषिः। निचत गायत्री छन्दः गणपति देवता तं ओम गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशम् अंकुशधारिणं वृदं च वरदं हस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकम्पिनं देवं जगत्कारणम् उच्चतम् आविर्भूतं च सृष्टादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो घातपतये नमो गणपतये नमः प्रमथपतये नमस्तेषु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतत् अथर्वशीर्षयुधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नेन बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति
सायं प्रातः प्रयुजातो पापो अपापो भवति सर्वत्राधियानो अपविघ्नो भवति धर्मार्थ काम मोक्षं च विन्दति इदम् अथर्वशीर्षं यशिष्याय न देयम् यदि मोहात् दास्यति स पापीयान् भवति शस्त्रावर्तनाद्यं यकामधीते तं तमनेन अनेन गणपति भिञ्जति स वाग्मी भवति चतुर्थ अस्नं जपति स विद्वान् भवति इति अथर्ववाक्यं ब्रह्माद् वरणं विद्वान् बिभेति कदाचनेति स यशोवान् भवति स मेघावान् भवति यो मोदकसहस्रेण यजति स वाग्मीफलमवाप्नोति यसाध्यं समिद्ध यजति स सर्वं लभते स सर्वं लभते ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमाससन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः।